सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। आसीत् कश्चन वणिक्। कदाचित् कश्चन ज्योतिषिकः तस्य गृहम् आगत्य तदीयां जन्मकुण्डलीं परिशील्य अवदत्, भवतः जातके गुरुः उच्चस्थाने अस्ति, अतः भवदीयं जीवनं सुखमयं भविष्यति सदापि। यदि भवान् प्रतिदिनं साधुसज्जनेभ्यः दीनदुःखिभ्यः च अन्नस्य वितरणं कुर्यात् तर्हि भवद्वंशीया पञ्चमी सन्ततिः अपि सुखेन जीवेत् इति। तदनन्तरदिनात् सः वणिक् महता प्रमाणेन अन्नवितरणम् आरब्धवान्। तथापि तस्य मनसि चिन्ता, मम षष्ठपरम्परायां जातानां का अवस्था भवेत् इति। तस्य एतां चिन्तां दृष्ट्वा तदीयः आप्तसहायकः अवदत्, भवत्समीपे या सम्पत्तिः स्यात् सा पञ्चमपरम्परीयाणाम् अपि सुखाय भवेत्। तदभ्यन्तरे भवत्कुले समर्थः कोऽपि जन्म प्राप्नुयात्। तस्य कारणतः भवत्कुलीयाः अग्रे अपि सुखेन तिष्ठेयुः इति। किन्तु एतस्मात् अपि वणिजः चिन्ता न अपगता। कदाचित् अन्नवितरणसमये कश्चन निर्धनः तेन एव मार्गेण गच्छन् दृष्टः वणिजा। सः तं निर्धनम् आहूय अवदत्, अन्नदानं प्रचलति, कृपया अन्नं नीयताम् इति। तदा सः निर्धनः अवदत्, आर्या, मध्याह्नाय यावत् आवश्यकं तावत् मया प्राप्तमस्ति, अतः इदानीं दानं स्वीकर्तुं न इच्छामि अहम्। सायङ्कालस्य निमित्तं नीयताम्। सायङ्कालनिमित्तम् अपि कुतश्चित् किमपि प्राप्तं स्यात्। गृहं गत्वा विचार्य प्रत्यागत्य तद्विषये वदिष्यामि इति उक्त्वा गृहं गत्वा प्रत्यागत्य सः अवदत्, सायङ्कालनिमित्तं गृहे तण्डुलादिकम् अस्ति, अतः मह्यं किमपि न आवश्यकम्। भवादृशः विरलः लोके, अतः सेवकद्वारा तण्डुलधान्यादिकं भवद्गृहं प्रति प्रेषयिष्यामि। कानिचन दिनानि निश्चिन्तता भवतु भवतः गृहे। वणिक् अवदत्, दयाघन, अद्यतनस्य आहारस्य व्यवस्था भगवता कल्पिता अस्ति। श्वस्तनस्य अपि आहारस्य व्यवस्थां सः एव कल्पयिष्यति, अतः भवत्तः किमपि स्वीकर्तुं न इच्छामि अहम्। अधिकस्य परिग्रहः पापाय, अन्येभ्यः दरिद्रेभ्यः दीयताम् अन्नादिकम् इति उक्त्वा सः निर्धनः ततः निर्गतः। एषः श्वस्तनव्यवस्था विषयम् अपि न चिन्तयति, अहं तु षष्ठपरम्परीयाणां विषये चिन्तयन्नस्मि। धिक् मां, धिक् मम अज्ञानम् इति स्वगतं वदन् सः वणिक् चिन्ताकारणं परित्यक्तवान्। तस्य मुखे शान्तिः स्थिरा जाता।